मार्कण्डेयकृतश्री वेङ्कटेश्वरवच कवचस्तोत्रम् नारायणं परब्रह्म सर्वकारणकारकम् प्रपत्ये वेङ्कटेशाख्यं तदेव कवचं मम सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु प्राणेशत् प्राणनिलयः प्राणं रक्षतु मे हरि आकाशराट्सतानाद आत्मानं मे सदावतु देवदेवोत्तममायादेहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानि ईश्वरः पालय ममकं कर्म साफल्यं यः प्रयच्छतु या एता वज्रकवचमवेद्यं वेङ्कटेशितु सायं प्रातः पटे नित्यं नृत्यं तरति निर्भयः श्री वेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णं ॐ नमो वेङ्कटेशाय ॐ नमो वेङ्कटेशाय ॐ नमो वेङ्कटेशाय नमः।